युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपन् श्वसन् प्रलपं विसृजन् गृह्णन् उन्निशन् निमिषन्नपि इन्द्रियाणेन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रविभावसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा करुणये तन्मुक्तः कामफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण कलेशक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यास्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न भोक्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव स्वीकृतं विभुः अज्ञानेन वृत्तं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नास्तितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मनः तन्निष्ठस्परायणः गच्छन्त पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्याविनयसम्पन्ने ब्रह्मणे गविहस्तिनि सुनिचैव स्वपाके च पण्डितः समदर्शनः इहैव कल्चिदसर्गः येषां नात्मे स्थितं मनः निर्दोषं हि समं ब्रह्म